श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षड्विंशः सर्गः। तद्वचः पथ्यमक्लीबम् सारणेनाभिभाषितम् निशम्य रावणो राजा प्रत्यभाषत सारणम्। यदि माम् अभियुञ्जीरन् देवगन्धर्वदानवाः नैव सीताम् प्रदास्यामि सर्वलोकभयादपि। त्वं तु सौम्य परित्रस्तः हरिभिः निर्जितो भृशम् प्रतिप्रदानम् अद्यैव सीतायाः साधु मन्यसे। को हि नाम सपत्नो माम् समरे जेतुमर्हति। इत्युक्त्वा परुषं वाक्यं रावणो राक्षसाधिपः आरुरोह ततः श्रीमान् प्रासादं हिमपाण्डुरम्। बहुतालसमुत्सेधं रावणोऽथ दिदृक्षया ताभ्यां चराभ्यां सहितः रावणः क्रोधमूर्च्छितः पश्यमानः समुद्रं च पर्वतांश्च वनानि च ददर्श पृथिवीदेशं सुसम्पूर्णं प्लवङ्गमैः। तदपारम् असङ्ख्येयं वानराणां महद्बलम् आलोक्य रावणो राजा परिपप्रच्छ सारणम्। येषां वानरमुख्यानां के शूराः के महाबलाः के पूर्वम् अभिवर्तन्ते महोत्साहाः समन्ततः। केषां शृणोति सुग्रीवः के वा यूथपयूथपाः सारणाचक्ष्वतत्त्वेन के प्रधानाः प्लवङ्गमाः। सारणो राक्षसेन्द्रस्य वचनं परिपृच्छतः आचचक्षेथ मुख्यज्ञः मुख्यांस्तांस्तु वनौकसः। एष योऽभिमुखो लङ्काम् नर्दंस्तिष्ठति वानरः यूथपानां सहस्राणां शतेन परिवारितः। यस्य घोषेण महता सप्राकारा सतोरणा लङ्का प्रवेपते सर्वा सशैलवनकानना। सर्वशाखा मृगेन्द्रस्य सुग्रीवस्य महात्मनः बलाग्रे तिष्ठते वीरः नीलो नामैष यूथपः। बाहू प्रगृह्य यः पद्भ्यां महीं गच्छति वीर्यवान् लङ्काम् अभिमुखः क्रोधात् अभीक्ष्णं च विजृम्भते। गिरिशृङ्गप्रतीकाशः पद्मकिञ्जल्कसन्निभः स्फोटयत्यभिसंरब्धः लाङ्गूलं च पुनः पुनः। यस्य लाङ्गूलशब्देन स्वनन्ति प्रदिशो दश येष वानरराजेन सुग्रीवेणाभिषेचितः
यौवराज्येऽङ्गदो नाम त्वामाह्वयति संयुगे वालिनः सदृशः पुत्रः सुग्रीवस्य सदा प्रियः राघवार्थे पराक्रान्तः शक्रार्थे वरुणो यथा एतस्य सा मतिः सर्वा यद्दृष्टा जनकात्मजा हनुमता वेगवता राघवस्य हितैषिणा बहूनि वानरेन्द्राणाम् एष यूथानि वीर्यवान् परिगृह्याभियाति त्वाम् स्वेनानीकेन दुर्जयः अनुवालिसुतस्यापि बलेन महतावृतः वीरः तिष्ठति सङ्ग्रामे सेतुहेतुरयं नलः ये तु विष्टभ्यगात्राणि क्ष्वेळयन्ति नदन्ति च उत्थाय च विजृम्भन्ते क्रोधेन हरिपुङ्गवाः ये ते दुष्प्रसहा घोराः चण्डाश्चण्डपराक्रमाः 800 10,000,000 च येनम् अनुगच्छन्ति वीराश्चन्दनवासिनः येषैवाशंसते लङ्काम् स्वेनानीकेन मर्दितुम् श्वेतो रजतसङ्काशः चपलो भीमविक्रमः बुद्धिमान् वानरो वीरः त्रिषु लोकेषु विश्रुतः तूर्णं सुग्रीवमागम्य पुनर्गच्छति सत्वरः विभजन् वानरीं सेनाम् अनीकानि प्रहर्षयन् यः पुरा गोमतीतीरे रम्यं पर्येति पर्वतम् नाम्ना संकोचनो नाम नानानगयुतो गिरिः तत्र राज्यं प्रशास्त्येषः कुमुदो नाम यूथपः योऽसौ 100,000,000 सहस्रं परिकर्षति यस्य वाला बहुव्यामाः दीर्घालाङ्गूलमाश्रिताः ताम्राः पीताः सिताः श्वेताः प्रकीर्णा घोरकर्मणः अदीनो रोषणश्चण्डः सङ्ग्रामम् अभिकाङ्क्षति येषोऽप्याशंसते लङ्काम् स्वेनानीकेन मर्दितुम् यस्त्वेष सिंहसङ्काशः कपिलो दीर्घलोचनः निभृतः प्रेक्षते लङ्काम् दिधक्षन्निव चक्षुषा विन्ध्यं कृष्णगिरिं सह्यं पर्वतं च सुदर्शनम् राजन् सततमध्यास्ते रम्भो नामैष यूथपः 100,000,000 30 हरिपुङ्गवाः यमेते वानराः शूराः चण्डाश्चण्डपराक्रमाः परिवार्यानुगच्छन्ति लङ्कां मर्दितुमोजसा यस्तु कर्णौ विवृणुते जृम्भते च पुनः पुनः न च संविजते मृत्योः न च युद्धाद्विधावति प्रकम्पते च रोषेण तिर्यक् च पुनरीक्षते
पश्यन् लाङ्गूलमपि च क्ष्वेळते च महाबलः महाजवो वीतभयः रम्यं साल्वेयपर्वतं राजन् सततमध्यास्ते शरभो नाम यूथपः एतस्य बलिनः सर्वे विहारानामयूथपाः राजन् शतसहस्राणि 40 तथैव च यस्तु मेघैवाकाशं महान् आवृत्य तिष्ठति मध्ये वानरवीराणां सुराणामिव वासवः भेरीणामिव सन्नादः यस्यैष श्रूयते महान् घोषः शाखामृगेन्द्राणां सङ्ग्रामम् अभिकाङ्क्षताम् एष पर्वतमध्यास्ते पारियात्रम् अनुत्तमम् युद्धे दुष्प्रसहो नित्यम् पनसो नाम यूथपः येनं शतसहस्राणां शतार्थं पर्युपासते यूथपश्रेष्ठं येषां यूथानि भागशः यस्तु भीमां प्रवल्गन्तीं चमूं तिष्ठति शोभयन् स्थितां तीरे समुद्रस्य द्वितीय इव सागरः एष दर्दुरसङ्काशः विनतो नाम यूथपः पिबंश्चरति पर्णासां नदीनाम् उत्तमां नदीम् 60 शतसहस्राणि बलमस्य प्लवङ्गमाः त्वामाह्वयति युद्धाय क्रोधनो नाम यूथपः विक्रान्ता बलवन्तश्च यथा यूथानि भागशः यस्तु गैरिकवर्णाभं वपुः पुष्यति वानरः अवमत्य सदा सर्वान् वानरान् बलदर्पितान् गवयो नाम तेजस्वी त्वां क्रोधादभिवर्तते येनं शतसहस्राणि 70 पर्युपासते येषैवाशंसते लङ्कां स्वेनानीकेन मर्दितुम् ये ते दुष्प्रसहा घोराः बलिनः कामरूपिणः यूथपश्रेष्ठाः येषां यूथानि भागशः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 26 सर्गः।